शेषात्। श्रीयादशैलशिखरे सततः प्रकाशौ भक्तानुरागभरितौ भवरोगवैद्यौ श्रीलक्ष्मी नृसिंहचरणौ शरणं प्रपद्ये। श्रीयादनामकमुनीन्द्रतपोविशेषात् श्रीयादशैलशिखरे सततः प्रकाशौ भक्तानुरागभरितौ भवरोगवैद्यौ श्रीलक्ष्मी नृसिंहचरणौ शरणं प्रपद्ये। देवस्वरूपविकृतेऽपि च नैजरूपौ सर्वोत्तरौ सुजनसङ्घनिसेव्यमानौ सर्वस्य जीवनकरौ सदृशस्वरूपौ श्रीलक्ष्मी नृसिंहचरणौ शरणं प्रपद्ये। लक्ष्मीशते प्रपत्ने सहकारभूतौ त्वत्तोऽत्यतिप्रियतमौ शरणागतानां रक्षाविचक्षणपटु करुणालयौ तौ श्रीलक्ष्मी नृसिंहचरणौ शरणं प्रपद्ये। प्रह्लादपौत्रबलिदानवभूमिदाना कालप्रकाशितनिजान्यजगन्यभावौ लोकप्रमाणकरणौ शुभदौ सुराणां श्रीलक्ष्मी नृसिंहचरणौ शरणं प्रपद्ये। गायाधवीयशुभमानसराजहंसौ वेदान्तकल्पतरूपल्लवसल्लजौ तौ सद्भक्तमूलधनमित्युदितप्रभावौ श्रीलक्ष्मी नृसिंहचरणौ शरणं प्रपद्ये। त्रैविक्रमे पथिवटुत्तमरामचन्द्र श्रीदण्डकाननपधे प्रथितः प्रकाशौ बृन्दावने व्रजवधूविरनप्रवृत्तौ श्रीलक्ष्मी नृसिंहचरणौ शरणं प्रपद्ये। त्रैविक्रमे पथिवटुत्तमरामचन्द्र श्रीदण्डकाननपधे प्रथितः प्रकाशौ बृन्दावने व्रजवधूविरनप्रवृत्तौ श्रीलक्ष्मी नृसिंहचरणौ शरणं प्रपद्ये। श्रीमन्नृसिंह तव दास्य रसैकवेषः दास्यादनन्यगतिकः त्वदधीनवृत्तिः भोगेऽप्यनन्यरसमेव भवेयमह्या जन्मान्तरेऽपि सुरलोकसुखेऽपि सत्यम्। श्रीमन्नृसिंह तव दास्य रसैकवेषः दास्यादनन्यगतिकः त्वदधीनवृत्तिः भोगेऽप्यनन्यरसमेव भवेयमह्या जन्मान्तरेऽपि सुरलोकसुखेऽपि सत्यम्। श्रीयादगिरिशृङ्गाग्रगुहामध्यविहारिणे सर्वलोकेश्वरायास्तु श्रीनृसिंहाय मङ्गलम्। श्रीयादगिरिशृङ्गाग्रगुहामध्यविहारिणे सर्वलोकेश्वरायास्तु श्रीनृसिंहाय मङ्गलम्। त्वामां कविलसल्लक्ष्मीबन्धवे लोकबन्धवे सूरिभोग्याय यादाद्रि श्रीनृसिंहाय मङ्गलम्। शङ्खचक्रप्रभामध्यराजद्विमलमूर्तये श्रीयादगिरिवासाय नारसिंहाय मङ्गलम्। गुहानिवसना सर्वहृद्गुहावाससूचनम्। कुर्वते सर्वलोकानां यादाद्रीशाय मङ्गलम्। नित्याय निरवद्याय नित्यवैभवशालिने नित्यवैभवदात्रे च श्रीनृसिंहाय मङ्गलम्। साधुलोकशरण्याय कामितार्थप्रदायिने आर्तार्तिहरणायास्तु श्रीनृसिंहाय मङ्गलम्। भुक्तिमुक्तिप्रदात्रे च शक्तिभक्तिप्रदायिने निर्वाणसुखरूपाय श्रीनृसिंहाय मङ्गलम्। जगत्कर्त्रे जगद्गोत्रे जगद्रूपाय वेधसे जगतांश्च निवासाय यादाद्रीशाय मङ्गलम्। अनेककोटिब्रह्माण्डैः कन्दुकाग्रेण नीलया केळीविलासलोलाय श्रीनृसिंहाय मङ्गलम्। सुरासुरनराणां च वानराणां च पक्षिणां दीनानां रक्षकायास्तु श्रीनृसिंहाय मङ्गलम्। दुष्टानां निग्रहं चैव शिष्टानां परिपालनम् युगपत्कुर्वते लक्ष्मीनारसिंहाय मङ्गलम्। प्रपञ्चवृक्षबीजाय निष्प्रपञ्चाय मायिने मायापनोदकायास्तु श्रीनृसिंहाय मङ्गलम्। सन्तानदानदीक्षाय सन्तानाय फलार्थिनाम् कौसल्या मुख्यसन्तानरूपिणे शुभमङ्गलम्। मङ्गलं नरसिंहाय मङ्गलं गुणसिन्धवे मङ्गलानां निवासाय यादाद्रीशाय मङ्गलम्। मङ्गलं नरसिंहाय मङ्गलं गुणसिन्धवे मङ्गलानां निवासाय यादाद्रीशाय मङ्गलम्। श्रीलक्ष्मीनृसिंह अष्टोत्तरशतनामस्तोत्रम्। ॐ नारसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेवः स्तम्भजश्चोग्रलोचनः रौद्रसर्वाद्भुतः श्रीमान् योगानन्दः त्रिविक्रमः हरिः कोलाहलश्चक्री विजयो जयवर्धनः पञ्चाननपरब्रह्म च अघोरो घोरविक्रमः ज्वलन्मुखो ज्वालमाली महाज्वालो महाप्रभुः निटलाक्षः सहस्राक्षो दुर्निरीक्षप्रतापनः महादंष्ट्रायुधप्राज्ञः चण्डकोपी सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुणभद्रो महाभद्रो बलभद्रः सुभद्रकः कराळो विकराळश्च विकर्ता सर्वकर्तृकः शिंशुमारः त्रिलोकात्मा ईशः सर्वेश्वरो विभुः भैरवाडम्बरो दिव्यश्च अच्युतः कविमाधवः। अथोक्षजोक्षरः शर्वो वनमाली वरप्रदः। विश्वम्भरोद्भुतो भव्यः श्रीविष्णुः पुरुषोत्तमः। अनघास्त्रो नगास्त्रश्च सूर्यज्योतिः सुरेश्वरः। सहस्रबाहुः सर्वज्ञः सर्वसिद्धिप्रदायकः। वज्रदंष्ट्रो वज्रनखो महादन्तः परं तपः। सर्वयन्त्रैकरूपश्च सर्वयन्त्रविदारणः। सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः। वैशाखशुक्लभूतोऽथ शरणागतवत्सलः। उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः। वेदत्रयप्रपूज्यश्च भगवान् परमेश्वरः। श्रीवत्साङ्गश्रीनिवासो जगद्व्यापी जगन्मयः। जगत्पालो जगन्नाथो महाकामो द्विरूपभृत्। परमात्मा परञ्ज्योतिः निर्गुणश्च नृकेसरे। परतत्त्वं परं धाम सच्चिदानन्दविग्रहः। लक्ष्मी नृसिंह सर्वात्मा धीरप्रह्लादपालकः। इदं श्रीमन्नृसिंहस्य नाम्नाम् अष्टोत्तरं शतम्। त्रिसन्ध्यं यः पठेद्भक्त्या सर्वाभीष्टमवाप्नुयात्। इदं श्रीमन्नृसिंहस्य नाम्नाम् अष्टोत्तरं शतम्। त्रिसन्ध्यं यः पठेद्भक्त्या सर्वाभीष्टमवाप्नुयात्। इति श्रीलक्ष्मीनरसिंह अष्टोत्तरशतनामस्तोत्रम्। ॐ देवताकार्यसिद्ध्यर्थं सवास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। आर्द्रमालाधरं शङ्खचक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं गद्रूजविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्धन्ति भयनाशनम्। श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदं श्रीशं दैत्येश्वरविदारिणं। श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। क्रूरग्रहैः पीडितानां भक्तानामभयप्रदं। श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं। श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। य इदं पठते नित्यं ऋणमोचनसञ्चितम्। अन्द्रिणो जायते सत्यो धनं शीघ्रमवाप्नुयात्। य इदं पठते नित्यं ऋणमोचनसञ्चितम्। अन्द्रिणो जायते सत्यो धनं शीघ्रमवाप्नुयात्। इति श्रीलक्ष्मीनृसिंह ऋणविमोचनस्तोत्रम्। वक्त्रभुजी वक्त्रियमिच्छसि चेत् नरहरिपूजां कुरु सततं। घटितिं बालं कृतिधृतिकुशलो बिम्बालं कृतिमातनुते। चेतो भृङ्गभ्रमसि वृथा भवमरुभूमौ विरसायां। भज भज लक्ष्मी नरसिंहा अनघपदसरसिजमकरन्दम्। सुक्तौ रजतप्रतिभा जाता कटकात्यक्तसमस्ता चेत् दुःखमयी ते संसृतिरेषा निवृत्तिदाने निपुणा स्यात्। चेतो भृङ्गभ्रमसि वृथा भवमरुभूमौ विरसायां। भज भज लक्ष्मी नरसिंहा अनघपदसरसिजमकरन्दम्। आकृतिसाम्याध्यान्मलिकुसुमे कलनलिनत्वभ्रममकरोः। गन्धरसा विहतिनु विद्येते विहलं धाम्यसि विषविरसेऽस्मिन्। चेतो भृङ्गभ्रमसि वृथा भवमरुभूमौ विरसायां। भज भज लक्ष्मी नरसिंह अनघपदसरसिजमकरन्दम्। सच्चन्दनवनितादिविषयान् सुकरान् मत्वा तत्र विहरसे गन्धफली सदृशाननुतेनि। भोगानन्तरदुःखकृतस्युः चेतो भृङ्गभ्रमसि वृथा भवमरुभूमौ विरसायां। भज भज लक्ष्मी नरसिंह अनघपदसरसिजमकरन्दम्। तव हितमेकं।